श्रीवाराहीदेवीस्तवं ध्यानम्। ऐङ्कारद्वयमध्यसंस्थितलसद्भूबीजवर्णात्मिकां दुष्टारातिजनाक्षिवक्त्रकरपदस्तम्भिनीं जृम्भिनीं लोकान् मोहयन्तीं दृशा च महासादंष्ट्रकरालकृतिं वार्तालीं प्रणतोऽस्मि सन्ततमहं घोणीं रथोपस्थितं। श्रीगिरिरथमध्यस्थां पौत्रिमुखीं चिद्गणैकसद्रूपां हलमुसलायुधहस्तां नौमि श्रीदण्डनायिकामम्बां। वाग्भवभूवागीसी बीजत्रयठार्णवैश्च संयुक्तां कवचास्त्रानलजायायतरूपां नौमि शुद्धवाराहीम्। स्वप्नफलबोधयित्रीं स्वप्नेशीं सर्वदुःखविनिहन्त्रीं नतजनशुभकारिणीं श्रीगिरिवदनां नौमि सच्चिदानन्दां। पञ्चदशवर्णविहितां पञ्चम्यम्बां सदा कृपालम्बाम् अञ्चितमणिमयभूषां चिन्तितफलदां नमामि वाराहीम्। विज्ञापन्निर्मूलनविद्येशीं सर्वदुःखविनिहन्त्रीं सकलजगस्तम्भनचतुरां श्रीस्तम्भिनी कलये। दशवर्णरूपमनुवरविशदां तुरगादिराजसंरूढं शुभदां दिव्यजगत्त्रयवासिनीं सुखदायिनीं सदा कलये। उद्धत्रीक्ष्मां जलनिधिमग्नां दंष्ट्राग्रलग्नभूगोलां भक्तनदिमोदमानाम् उन्मत्ताकारभैरवीं वन्दे। सप्तदशाक्षररूपां सप्तोदधिपीठमध्यगां दिव्यां भक्तार्तिनाशनिपुणां भवभयविध्वंसिनीं परां वन्दे। नीलतुरगादिरूढां नीलाञ्चितवस्त्रभूषणोपेतां नीलाभां सर्वतिरस्करिणीं सम्भावये महामायां। सलसङ्ख्यमन्त्ररूपां विलसद्भूषां विचित्रवस्त्राढ्यां सुललिततन्वीं नीलां कलये पशुवर्गमोहिनीं देवीं। वैरीकृतसकलभीकरकृत्या विध्वंसिनीं करालस्यां शत्रुगणभीमरूपां ध्याये त्वां श्रीकिरातवाराहीं। चत्वारिंशद्वर्णकमनुरूपां सूर्यकोटिसङ्कासां देवीं सिंहतुरङ्गां विविधायुधधारिणीं कीटीं नौमि। धूमाकारविकारां धूमनलसन्निभां सदा मत्तां परिपन्थियूदहन्त्रीं वन्दे नित्यं च धूम्रवाराहीं। वर्णचतुर्विंशतिकां मन्त्रेशीं समदमहिषपृष्ठस्थाम् उग्रां विनीलदेहां ध्याये गिरिवक्त्रदेवतां नित्यं। बिन्दुगणतात्मकोणां गजदलावृत्तत्रयात्मिकां दिव्यां सदनत्रयसंशोभितचक्रस्तां नौमि सिद्धवाराहीं। वाराही स्तोत्रमेतद्यः प्रपठेद्भक्तिसंयुतः स वै प्राप्नोति सततं सर्वसौख्यास्पदं पदम्। इति श्रीवाराही देवी स्तवं सम्पूर्णम्।